प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः आर्थिक परामर्श परिषदः सदस्यैः साकं विहितोपवेशनस्य अध्यक्षता विहिता। उपवेशने परिषदीय सदस्याः प्रधानमन्त्री च भारतस्य आर्थिक वृद्धि उन्नेतुं विभिन्न विचाराणाम् उपायानां च विषये चर्चितवन्तौ। जीवनस्तरे व्यापारे च सुगमताम् आनेतुम् अपि विचार विमर्शः जातः। सदस्यैः पश्चिम एशिया संघर्षे भारत विश्वे च परिलक्षितानां प्रभावानाम् आकलन विषयेऽपि सम्भाषणं कृतम्। विदेश मंत्री डॉक्टर एस जयशंकरः ह्यः सायंकाले नवदिल्ल्यां नेपालदेशस्य विदेश मन्त्रिणा शिशिर खनाल इत्यनेन सह वार्तालापम् अकरोत्। नेपालदेशस्य विदेश मन्त्रालयेन उक्तं यत् उपवेशनावधौ उभौ पक्षौ परस्पर हितानां विषयेषु चर्चितवन्तौ, यस्मिन् व्यापारः, निवेशः, सम्पर्कः, ऊर्जा, जनसम्पर्क इत्यादिषु प्रमुखेषु क्षेत्रेषु सहकारं वर्धितुं शक्यते। विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अवदत् यत् इयं यात्रा भारत नेपाल देशयोः विशेष सहभागित्वम् इतोपि सुदृढं करिष्यति। सः अवोचत् यत् द्वयोः देशयोः मध्ये चर्चासु विकास सहयोगः, जनेषु सम्बन्धः, व्यापारः, निवेशादि विस्तृताः कार्यक्रमाः सम्मिलिताः सन्ति। पंजाब राज्ये ह्यः प्रातः फिरोजपुर फाजिल्का मार्गे एकस्यैव कुटुम्बस्य सदस्यान् वहन्तं वाहनस्य ट्रक्यानेन सह संघट्टे न्यूनातिन्यूनं 9 जनाः मृताः, 22 जनाः च व्रणिताः। पीडिताः सर्वे एकस्यैव कुटुम्बस्य सदस्याः आसन्, ये परिवारे मृतस्य एकस्य जनस्य अस्थि विसर्जनाय व्यासनद्यां गच्छन्तः आसन्। तदैव एषा दुर्घटना अभवत्। बहवः जनाः घटनास्थले एव मृताः इति कथ्यते। अपि च व्रणिताः चिकित्सायै फिरोजपुर सिविल चिकित्सालये, फरीदकोट चिकित्सकीय महाविद्यालये च प्रेषिताः। सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा परिषद अंक सत्यापनार्थं सहैव पुनर्मूल्यांकनार्थम् आवेदनं प्रस्तुते अन्तिमा तिथिः अद्य पर्यन्तं वर्धिता। सामाजिक अन्तर्जालीय पटले एकेन सन्देशेन परिषदा प्रख्यापितं यत् छात्राः इदानीम् अद्य मध्यरात्रि यावत् स्व आवेदनानि प्रस्तोतुं शक्नुवन्ति। सीबीएसई परिषदा प्रोदीरितं यत् छात्रहितं मनसि निधाय आवेदन प्रक्रियां पूरयितुं छात्रेभ्यः अतिरिक्त समय प्रदानाय एषः निर्णयः स्वीकृतः। एतस्मात् पूर्वम् आवेदनस्य अन्तिमा तिथिः अस्य मासस्य 6 दिनाङ्कं यावत् आसीत्। परिषदा सर्वेभ्यः योग्य छात्रेभ्यः परामर्शं यत् ते निर्धारित समये एव स्व आवेदन प्रक्रियां सम्पादयन्तु। केन्द्रीय युवा कार्य क्रीडा मंत्री मनसुख मांडवीयः ह्यः भाषितवान् यत् भारतीय युवजनाः राष्ट्रस्य महत्तमा शक्तिः विद्यन्ते, तथा च ते 47-उत्तर-2000 विकसित भारतस्य स्वप्नं प्रत्यक्षीकरणे प्रमुखां भूमिकां निर्वहिष्यन्ति। नवदिल्ल्यां समायोजिते विकसित भारताय युवा मम भारतं युवा सम्मेलनं सम्बोधयन् असौ उक्तवान् यत् प्रधानमन्त्रिणा नरेन्द्र मोदिना यूनां विचाराणां स्वाभिलाषाणां राष्ट्रिय निर्माणाय स्वैच्छिक सेवाभावस्य आदान प्रदानार्थं मम भारतम् इति मञ्चः विनिर्मितः। दिल्ल्यारक्षि दलेन मालवीय नगर अग्निकाण्डस्य सम्बन्धे केशव नेगी नामाख्यं भोजनालयस्य पाचकः निगृहीतः। एषः अग्निकाण्डः अस्य मासस्य 3 दिवसे मालवीय नगर स्थिते एकस्मिन् भोजनालये सञ्जातः। रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् भारतम् अद्यापि विश्वस्य शीघ्रतम वर्धमानानां प्रमुख अर्थव्यवस्थानां मध्ये विशिष्ट स्थानं धारयति। साम्प्रतं बहवः देशाः आर्थिक अनिश्चिततां सम्मुखीकुर्वन्ति। गत प्रवर्तमान वित्तवर्षयोः मध्ये 7.7% सकल गृहोत्पादन
वृद्धेः उल्लेखं कुर्वन् श्री सिंहः अवदत् यत् एषा उपलब्धिः भारतीय अर्थव्यवस्थायाः दृढताम् अथ अन्तर्निहितं सामर्थ्यं प्रदर्शयति इति वार्ताः। धन्यवादाः।